Estoy no, no, म्हणजे श्रीयंत्रावर पण पूजा केली तर चालते ना? हो. हॅलो. ज्यांना अजूनही करायची इच्छा असेल तर त्यांनी अजूनही करू शकता. तुम्ही श्रीयंत्रावर चालू शकते किंवा तुमच्याकडे लक्ष्मीची जर टाक असेल तर त्या टाकेवर चालू शकेल. लक्ष्मीचा जर कोणाकडे कॉइन असेल कॉइनवर सुद्धा पूजा चालू शकते. काहीच जर नसेल फोटोवर सुद्धा तुम्हाला पूजा करता येईल. चालते का? मूर्ती किंवा नुसत्या फोटोवर सुद्धा तुम्हाला पूजा करता येईल. आपला पूर्ण प्रोग्राम अशा पद्धतीने असणार आहे. सुरुवातीला सर्व मंगल मांगल्य आपण प्रार्थना घेणार आहोत. त्यानंतर विनियोग हा ध्यानम आणि नंतर आपण अभिषेक करणार आहोत मूर्तीवर. अभिषेक नंतर आपण ललिता सहस्त्रनाम म्हणता म्हणता कुंकुमार्चन प्रत्येकाने करायचं आहे देवीवर. पूर्ण ललिता सहस्त्रनाम 1000 नाम आपल्याला घ्यायचे आहेत आणि त्याच्यानंतर धूप दीप नैवेद्य दाखवून आपल्याला आरती करायची आहे. 5 आरत्या आपण सोबत घेणार आहोत. ज्यालाही कोणाला जर आरती म्हणायची इच्छा असेल त्यांनी फक्त हँड रेज करून ठेवा की मला इच्छा आहे. फक्त 5 आरत्या आपण घेणार आहोत. त्यातून बघून म्हटली तरी चालतंय ना? हो, आरती बघून म्हणली तरी चालेल. ठीक आहे. हो, मला फक्त मेसेज करून ठेवा म्हणजे मग त्याला त्याप्रमाणे मॅनेज करता येईल आपल्याला. मोबाईल 2 मिनिटं थांबून मी पाणी पिणार आहे. चालेल चालेल, हरकत नाही ते. माझ्या घरात दिसतीये का पूजा? हे मला 1000 नाव घ्यायला 40 मिनिटं लागले ताई. हो ना, बरोबर. 1 तास लागेल पूर्ण व्हायला, 1 तास लागेल. अगदी अगदी, काही हरकत नाही. आपण आधीच थोडस आहे ना, त्याला 15-1 मिनिटं लागेल ना. नमस्कार ताई सर्वांना, जय श्रीकृष्ण. चालेल, आपण सुरू करूयात. सुजाता ताई तुमच्याकडे सूत्र हाती देते आता. ओम सर्वमंगल मांगल्ये शिवे सर्वाधिके शरण्ये त्र्यंबके नारायणी नमोस्तुते. तस्य श्री ललिता सहस्रनाम स्तोत्र महामंत्रस्य वशिन्यादि वाग्देवता ऋषयः अनुष्टुप् छन्दः श्री ललिता महात्रिपुर सुंदरी देवता ऐं बीजं सौ शक्तिः क्लीं कीलकं श्री ललिता महात्रिपुर सुंदरी प्रसाद सिद्ध्यर्थे जपे विनियोगः. ध्यानं सिन्दूरारुण विग्रहां त्रिनयनां माणिक्य मौलिस्फुर नायक शेखरां स्मितमुपि आपीन वक्षोरुहां पाणिभ्यामणि पूर्णरत्नचष्टं रक्तोत्पलं बिभ्रतीं सौम्यां रक्तघटस्थरक्तचरणां ध्यायेत् परामम्बिकाम् अरुणां करुणां तरङ्गिताक्षीं धृतपाशाङ्कुशपुष्पबाणचापं अणिमादिभिरावृतामयूखै अहमित्येव विभावये भवानीं ध्यायेत् पद्मासनस्थां विकसितवदनां पद्मपत्रायताक्षीं हेमाभां पीतवस्त्रं करकलितरसद्देम पद्मं वराङ्गीं सर्वालङ्कारयुक्तां सततमभयदां भक्तनम्रां भवानीं श्रीविद्यां शान्तमूर्तिं सकलसुरनुतां सर्वसम्पत्प्रदात्रीं सकुङ्कुमविलेपनां कलिकचुम्बिकस्तूरिकां समन्दहसिते क्षणां सशरचापपाशाङ्कुशां अशेषजनमोहिनीं अरुणमाल्यभूषाम्बरां जपाकुसुमभासुरां जपविधौ स्मरेदम्बिकाम्. अभिषेक करूया. श्री सूक्त म्हणत म्हणत आपण अभिषेक करूया. आधी पाण्याने 5 श्लोक होईपर्यंत पाण्याने अभिषेक करूया, नंतर दूध किंवा पंचामृताने अभिषेक करूया. अभिषेक पूर्ण झाल्यावर मी सांगते, नंतर स्वच्छ पाण्याने परत चांगलं धुवून टॉवेलने पुसून परत एक दुसरा तांबण्यामध्ये आपण ही मूर्ती ठेवूया आणि नंतर कुंकुमार्चन चालू करूया। श्री सूक्तम ओम हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं कान्तिदो ममापः तां मापः जातवेदो चन्द्रां हिरण्मयीं विद्धेयं कामश्वं पुरुषाणहम् अश्वपूर्वां रथमध्यां हस्तिनाथप्रबोधिनीं श्रियं देवीमुपाह्वये श्रीमार्देवीतां सोऽस्मितां हिरण्यप्राकारामार्गां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां वर्णां गोपह्वये श्रियं चन्द्रां प्रभासां श्रियं लोके देवजुषामुदारां तां पद्मिनीं शरणमहं प्रपद्ये शृणोमि। आता दुधाने किंवा पंचामृताने अभिषेक करा। आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोत बिल्वः तस्य फलानि तपसानुदन्तो मायान्तरायाश्च बाह्या अलक्ष्मीः उपैतु मां देवसककीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मि कीर्तिं वृद्धिं ददातु मे। क्षुप्तिपासामलां ज्येष्ठामलक्ष्मीं नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वानिर्णुद मे गृहात्। गन्धद्वारां दुरादर्शां नित्यपुष्टां करीषिणीम् ईश्वरीं सर्वभूतानां तामिवोपह्वये श्रियम्। मनसः काममापूतिं वाचः सत्यमशीमहि पशूनां रूपमन्यस्य वैशिष्यतां यशः। कर्दमेन प्रजाभूता मयि सम्भव कर्दमा श्रियं वासय मे कुले मातरं पद्ममालिनीम्। आपसृजन्तु स्निग्धामि चिक्लीतव समे गृहे निच देवीं मातरं श्रियं वासय मे कुले। आर्द्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह। आर्द्रां व्यकरणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो ममावह। ताम् आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयं गामश्वं पुरुषाणाम्। यशुचि प्रयतो भूत्वा जुहुयादाज्यमन्वहं श्रियः पञ्चदशर्चं च श्रीकामः सततं जपेत्। पद्मानने पद्मिनी पद्मपत्रे पद्मप्रिये पद्मदलायताक्षी विश्वप्रिये विश्वमनोनुकूले तत्पादपद्मं मयि सन्निधस्व। पद्मानने पद्मऊरु पद्माक्षी पद्मसम्भवे तन्मे भजसि पद्माक्षी येन सौख्यं लभाम्यहम्। अश्वदायी गोदायी धनदायी महाधने धनं मे लभतां देवी सर्वकामांश देहि मे। पुत्रपौत्रधनं धान्यं हस्तस्वादिगवेरथं प्रजानां भवसि माता आयुष्मन्तं करोतु मे। धनमग्निर्धनं वायुर्धनं सूर्योधनं वसुः धनमिन्द्रो बृहस्पतिर्वरुणं धनमश्विनां वैनतेय सोमं पिबतु वृत्रः सोमं धनस्य सोमिनो मह्यं ददातु सोमिनः। न क्रोधो न च मात्सर्यं न लोभो नाशुभामतिः भवन्ति कृतपुण्या। अन्यानां भक्तानां श्रीसूक्तं जपेत्। सरसिजनिलये सरोजहस्ते धवलतराङ्कुशगन्धमाल्यशोभे भगवती हरिवल्लभे मनोज्ञे त्रिभुवनभुक्तिकरि प्रसीद मह्यम्। विष्णुपत्नीं क्षमां देवीं माधवीं माधवप्रियां लक्ष्मीं प्रियसखीं देवी नमामच्युतवल्लभाम्। महालक्ष्मी च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मी प्रचोदयात्। आनन्दकर्दमश्रीतक्लीचिक्लीत इति विश्रुताः ऋषयश्रिय पुत्रांश श्रीदेवी देवता चन्द्राभां श्रियमीशानां सूर्याभां श्रियमीश्वरीं चन्द्रसूर्याग्निसङ्काशं श्रियं लक्ष्मीमुपाह्वये। श्रीवर्चस्वमायुष्यमारोग्य आमृधाच्चु शुभानं महीयते। धनं धान्यं पशुं बहुपुत्रलाभं शतसंवत्सरं दीर्घमायुः ऋणं रोगश्च दारिद्र्यं पापक्षुदं मृत्यवः भयं शोकमनस्तापा नश्यन्तु मम सर्वदा। इति श्रीसूक्तं समाप्तम्। तर श्रीसूक्तांनी आपण अभिषेक केला। आता मूर्ती चांगलं शुद्ध पाण्याने धुवून घ्या। पुसून घ्या। तरी पुसून घेतलं पाणी। हळद कुंकू आणि थोडस अक्षत घाला, फूल ठेवा आणि ते दुसरं तांबणमध्ये ठेवा। सगळे तयार आहात? हळदी कुंकू अक्षर घालून आता आम्ही 1000 नामावली सहित कुंकुमार्चन करतोय। मी एक एक नामावली म्हणते आणि थोडस कुंकुम वाहत राहते। कुंकुम हे 3 बोटांनी घालायचं। ताई तुम्ही एकदा सांगणार, दाखवणार? सुचिता ताई? हो, आपण अशी हा मुद्रा हा बघून घ्या एकदा कसं व्हायचं आहे ते। हे 3 बोट, आपले 2 बोट जे आहेत हे वर राहिले पाहिजे आणि फक्त 3च बोटांनी आपल्याला कुंकुम वाहायचं आहे। थोडा थोडा, हा थोडं थोडं। सुरू करू? सगळं तयार आहात? हो, प्रत्येक जण तयार असेल तर आपण सुरू करूयात पुढचा। हो, त्यांची पूजा झाली, हरकत नाही, सुरू करूयात आपण। ओम ऐं ह्रीं श्रीं श्री श्रीमात्रे नमः। ओम श्रीमात्रे नमः। ओम श्री महाराज्ञे नमः। ओम श्रीमत्सिंहासनेश्वर्यै नमः। ओम चिदग्निकुण्डसम्भूतायै नमः। ओम देवकार्यसमुद्यत्यायै नमः। ओम उद्यद्भानुसहस्राभायै नमः। ॐ चतुर्बाहु समन्वितायै नमः। ॐ रागस्वरूप पाषाढ्यायै नमः। ॐ क्रोधाङ्काराङ्कुशाक्षोज्ज्वलायै नमः। ॐ मनोरूपेक्षुकोदण्डायै नमः। ॐ पञ्चतन्मात्रसायकायै नमः। ॐ निजारूढ प्रभापूरमज्जद्ब्रह्माण्डमण्डलायै नमः। ॐ चम्पकाशोकपुन्नागसौगन्धिकरसत्कचायै नमः। ॐ कुरुविन्दमणिश्रेणिकनत्कोटीरमण्डितायै नमः। ॐ अष्टमी चन्द्रविभ्राजदलिकस्थलशोभितायै नमः। ॐ मुखचन्द्रकलङ्काभमृगनाभिविशेषकायै नमः। ॐ वदनस्वरमाङ्गल्यग्रहतोरणचिल्लिकायै नमः। ॐ वक्त्रलक्ष्मी परिवाह चलन्मीनाभनोचनायै नमः। ॐ नवचम्पकपुष्पाभनासादण्डविराजितायै नमः। ॐ ताराकान्तितिरस्कारिनासाभरणभासुरायै नमः। ॐ कदम्बमञ्जलीक्लप्तकर्णपूरमनोहरायै नमः। ॐ ताटङ्कयुगलीभूततपनोडुपमण्डलायै नमः। ॐ पद्मरागशिलादर्शपरिभाविकपोलभुवे नमः। ॐ नवविद्रुमबिम्बश्रीन्यक्कारिदशनच्चदायै नमः। ॐ शुद्धविद्याङ्कुराकारद्विजपङ्क्तिद्वयोज्ज्वलायै नमः। ॐ कर्पूरवीटिकामोदसमाकर्षदिगन्तरायै नमः। ॐ निजसल्लापमाधुर्यविनिभत्सितकच्छप्यै नमः। ॐ मन्दस्मितप्रभापूरमज्जत्कामेशमानसायै नमः। ॐ अनाकलितसादृश्यचुबुकश्रीविराजितायै नमः। ॐ कामेशबद्धमाङ्गल्यसूत्रशोभितकन्दरायै नमः। ॐ कनकाङ्गदकेयूरकमनीयभुजान्वितायै नमः। ॐ रत्नग्रीवेय चिन्ताकलोलमुक्ताफलान्वितायै नमः। ॐ कामेश्वर प्रेमरत्नमणिप्रतिपणस्तन्यै नमः। ॐ नाभ्यालबालरोमाललिताफलकुचद्वय्यै नमः। ॐ लक्षलोमलताधारतासमुन्नेयमध्यमायै नमः। ॐ स्तनभारदलन्मध्यपट्टबन्धवलित्रयायै नमः। ॐ अरुणारुणकौस्तुम्भवस्त्रभास्वत्कटीतटै नमः। ॐ रत्नकङ्कणिकारम्यरशनादामभूषितायै नमः। ॐ कामेशज्ञातसौभाग्यमाध्वोरुद्वयान्वितायै नमः। ॐ माणिक्यमुकुटाकारजानुद्वयविराजितायै नमः। ॐ इन्द्रगोपपरिक्षिप्तस्मरतूणां भञ्जकायै नमः। ॐ गूढगुल्फायै नमः। ॐ कूर्मपृष्ठजयिष्णुप्रपदान्वितायै नमः। ॐ नकदिदिति सञ्चन्ननमज्जनतमो गुणायै नमः। ॐ पदद्वयप्रभाजालपराकृतसरोरुहायै नमः। ॐ सिञ्जानमणिमञ्जीरमण्डितश्रीपदाम्बुजायै नमः। ॐ मरालीमन्दगमनायै नमः। ॐ महालावण्यशेवदये नमः। ॐ सर्वारुणायै नमः। ॐ अनवद्याङ्ग्यै नमः। ॐ सर्वाभरणभूषितायै नमः। ॐ शिवकामेश्वराङ्कस्तायै नमः। ॐ शिवायै नमः। ॐ स्वाधीनवल्लभायै नमः। ॐ सुमेरुमध्यशृङ्गस्थायै नमः। ॐ श्रीमन्नगरनायिकायै नमः। ॐ चिन्तामणिग्रहान्तस्थायै नमः। ॐ पञ्चब्रह्मासनस्थितायै नमः। ॐ महापद्माटवी संस्थायै नमः। ॐ कदम्बवनवासिन्यै नमः। ॐ सुधासागरमध्यस्थायै नमः। ॐ कामाक्ष्यै नमः। ॐ कामदायिन्यै नमः। ॐ देवर्षिगणसम्भूतस्तूयमानात्मवैभवायै नमः। ॐ भण्डासुरवधोद्युक्तशक्तिसेनासमन्वितायै नमः। नमः। ॐ सम्पत्करी समारूढ सिन्दूर व्रज सेवितायै नमः। ॐ अश्वारूढाधिष्ठिताश्वकोटिकोटि विरावृतायै नमः। ॐ चक्रराजरथारूढ सर्वायुध परीक्षतायै नमः। ॐ गेयचक्ररथारूढ परिसेवितायै नमः। ॐ गिरिचक्ररथारूढ दण्डनाथापुरस्तायै नमः। ॐ ज्वालामालिनिकाक्षिप्त वन्यप्राकारमध्यगायै नमः। ॐ भण्डसैन्यवधोद्युक्त शक्तिविक्रमहर्षितायै नमः। ॐ नित्यापराक्रमाटोपनिरीक्षण समुत्सुकायै नमः। ॐ भण्डपुत्रवधोद्युक्त बालाविक्रमनन्दितायै नमः। ॐ मन्त्रिणम्बा विरचित विशङ्गवदतोषितायै नमः। ॐ विशुक्रप्राणहरणवारा वाराहि वीर्यनन्दितायै नमः। ॐ कामेश्वरमुपालोककल्पित श्रीगणेश्वरायै नमः। ॐ महागणेश निर्विघ्न विघ्नयन्त्र प्रहर्षितायै नमः। ॐ बण्डासुरेन्द्र निर्मुक्त शस्त्र प्रत्यस्त वर्षिण्यै नमः। ॐ कराङ्गुलीनकोत्पन्न नारायण दशाकृते नमः। ॐ महापाशुपतास्त्राग्नि निर्दग्धासुर सैनिकायै नमः। ॐ कामेश्वरार्थ निर्दग्ध सबण्डासुरशून्यकायै नमः। ॐ ब्रह्मोपेन्द्र महेन्द्रादिदेव संस्तुत वैभवायै नमः। ॐ हरनेताग्नि संदग्ध काम सञ्जीवनौषधै नमः। ॐ श्रीमद्भागवकूटैकस्वरूप मुख पङ्कजायै नमः। ॐ कण्ठान्तकटिपर्यन्त मध्यकूटस्वरूपिण्यै नमः। ॐ शक्तिकूटैकतापन्न कड्यदोभागधारिण्यै नमः। ॐ मूलमन्त्रात्मिकायै नमः। ॐ मूलकूटत्रयकलेवरायै नमः। ॐ कुलामृतैकरसिकायै नमः। ॐ कुलसङ्केतपालिन्यै नमः। ॐ कुलाङ्गनायै नमः। ॐ कुलान्तस्थायै नमः। ॐ कौलिन्यै नमः। ॐ कुलयोगिन्यै नमः। ॐ अकुलायै नमः। ॐ समयान्तस्थायै नमः। ॐ समयाचारतत्परायै नमः। ॐ मूलाधारैकनिलयायै नमः। ॐ ब्रह्मग्रन्थिविभेदिन्यै नमः। ॐ विष्णुग्रन्थिविभेदिन्यै नमः। ॐ आज्ञाचक्रान्तरालस्थायै नमः। ॐ रुद्रग्रन्थिविभेदिन्यै नमः। ॐ सहस्राराम्बुजारूढायै नमः। ॐ सुधासाराभिवर्षिण्यै नमः। ॐ तडिल्लता समरुचै नमः। ॐ षट्चक्रोपरि संस्थितायै नमः। ॐ महासत्यै नमः। ॐ कुण्डलिन्यै नमः। ॐ विसतन्तुतनीयस्यै नमः। ॐ भवान्यै नमः। ॐ भावनागम्यायै नमः। ॐ भवारण्यकुठारिकायै नमः। ॐ भद्रप्रियायै नमः। ॐ भद्रमूर्त्यै नमः। ॐ भक्तसौभाग्यदायिन्यै नमः। ॐ भक्तिप्रियायै नमः। ॐ भक्तिगम्यायै नमः। ॐ भक्तिवश्यायै नमः। ॐ भयापहायै नमः। ॐ शाम्भव्यै नमः। ॐ शारदाराध्यायै नमः। ॐ शर्वाण्यै नमः। ॐ शर्मदायिन्यै नमः। ॐ शाङ्कर्यै नमः। ॐ श्रीकर्यै नमः। ॐ स्वाद्वै नमः। ॐ शरच्चन्द्रनिभाननायै नमः। ॐ शातोदर्यै नमः। ॐ शान्तिमत्यै नमः। ॐ निराधारायै नमः। ॐ निरञ्जनायै नमः। ॐ निर्लेपायै नमः। ॐ निर्मलायै नमः। ॐ नित्यायै नमः। ॐ निराकारायै नमः। ॐ निराकुलायै नमः। ॐ निर्गुणायै नमः। ॐ निष्कलायै नमः। ॐ शान्तायै नमः। ॐ निष्कामायै नमः। ॐ निरुपप्लवायै नमः। ॐ नित्यमुक्तायै नमः। ॐ निर्विकारायै नमः। ॐ निष्प्रपञ्चायै नमः। ॐ निराश्रयायै नमः। ॐ नित्यशुद्धायै नमः। ॐ नित्यबुद्धायै नमः। ॐ निरवध्यायै नमः। ॐ निरन्तरायै नमः। ॐ निष्कारणायै नमः। ॐ निष्कलङ्कायै नमः। ॐ निरुपाधये नमः। ॐ निरीश्वरायै नमः। ॐ निरागायै नमः। ॐ रागमथन्यै नमः। ॐ निर्मदायै नमः। ॐ मदनाशिन्यै नमः। ॐ निश्चिन्तायै नमः। ॐ निरहङ्कारायै नमः। ॐ निर्मोहायै नमः। ॐ मोहनाशिन्यै नमः। ॐ निर्ममायै नमः। ॐ ममताहन्त्रै नमः। ॐ निष्पापायै नमः। ॐ पापनाशिन्यै नमः। ॐ निष्क्रोधायै नमः। ॐ क्रोधशमन्यै नमः। ॐ निर्लोभायै नमः। ॐ लोभनाशिन्यै नमः। ॐ निस्संशयायै नमः। ॐ संशयज्ञै नमः। ॐ निर्भवायै नमः। ॐ भवनाशिन्यै नमः। ॐ निर्विकल्पायै नमः। ॐ निराबाधायै नमः। ॐ निर्भेदायै नमः। ॐ भेदनाशिन्यै नमः। ॐ निर्नाशायै नमः। ॐ मृत्युमतन्यै नमः। ॐ निष्क्रियायै नमः। ॐ निष्परिग्रहायै नमः। ॐ निस्तुलायै नमः। ॐ नीलचिकुरायै नमः। ॐ निरपायायै नमः। ॐ निरत्ययायै नमः। ॐ दुर्लभायै नमः। ॐ दुर्गमायै नमः। ॐ दुर्गायै नमः। ॐ दुःखहन्त्रे नमः। ॐ सुखप्रदायै नमः। ॐ दुष्टदूरायै नमः। ॐ दुराचारशमन्यै नमः। ॐ दोषवर्जिताय नमः। ॐ सर्वज्ञायै नमः। ॐ सान्द्रकरुणायै नमः। ॐ समानाधिकवर्जितायै नमः। ॐ सर्वशक्तिमय्यै नमः। ॐ सर्वमङ्गलायै नमः। ॐ सद्गतिप्रदायै नमः। ॐ सर्वेश्वर्यै नमः। ॐ सर्वमयै नमः। ॐ सर्वमन्त्रस्वरूपिण्यै नमः। ॐ सर्वयन्त्रात्मिकायै नमः। ॐ सर्वतन्त्ररूपायै नमः। ॐ मनोन्मय्यै नमः। ॐ माहेश्वर्यै नमः। ॐ महादेव्यै नमः। ॐ महालक्ष्म्यै नमः। ॐ मृडप्रियायै नमः। ॐ महारूपायै नमः। ॐ महापूजायै नमः। ॐ महापातकनाशिन्यै नमः। ॐ महामायायै नमः। ॐ महासत्त्वायै नमः। ॐ महाशक्त्यै नमः। ॐ महारथ्यै नमः। ॐ महाभोगायै नमः। ॐ महेश्वर्यायै नमः। ॐ महावीर्यायै नमः। ॐ महाबलायै नमः। ॐ महाबुद्ध्यै नमः। ॐ महासिद्ध्यै नमः। ॐ महायोगेश्वर्यै योगेश्वरेश्वर्यै नमः। ॐ महातन्त्रायै नमः। ॐ महामन्त्रायै नमः। ॐ महायन्त्रायै नमः। ॐ महासनायै नमः। ॐ महायागक्रमाराध्यायै नमः। ॐ महाभैरवपूजितायै नमः। ॐ महेश्वर महाकल्प महाताण्डव साक्षिण्यै नमः। ॐ महाकामेश महिष्यै नमः। ॐ महात्रिपुरसुन्दर्यै नमः। ॐ चतुष्षष्टुपचाराढ्यायै नमः। ॐ चतुष्षष्टिकलामय्यै नमः। ॐ महाचतुष्षष्टिकोटियोगिनि गणसेवितायै नमः। ॐ मनुविद्यायै नमः। ॐ चन्द्रविद्यायै नमः। ॐ चन्द्रमण्डलमध्यगायै नमः। ॐ चारुरूपायै नमः। ॐ चारुहासायै नमः। ॐ चारुचन्द्रकलाधरायै नमः। ॐ चराचर जगन्नाथायै नमः। ॐ चक्रराजनिकेतनायै नमः। ॐ पार्वत्यै नमः। ॐ पद्मनयनायै नमः। ॐ पद्मरागसमप्रभायै नमः। ॐ पञ्चप्रेतासनासीनायै नमः। ॐ पञ्चब्रह्मस्वरूपिण्यै नमः। ॐ चिन्मये नमः। ॐ परमानन्दाय नमः। ॐ विज्ञानघनरूपिण्ये नमः। ॐ ध्यानगात्रधेयरूपाय नमः। ॐ धर्माधर्मविवर्जिताय नमः। ॐ विश्वरूपाय नमः। ॐ जागरणे नमः। ॐ स्वपन्ति ॐ दये नमः। ॐ सर्वावस्था विवर्जिताय नमः। ॐ षष्टिकर्ते नमः। ॐ ब्रह्मरूपाय नमः। ॐ गोप्त्यै नमः। ॐ गोविन्दरूपिण्ये नमः। ॐ संहारिण्ये नमः। ॐ रुद्ररूपाय नमः। ॐ तिरोधानकर्यै नमः। ॐ ईश्वर्यै नमः। ॐ सदाशिवाय नमः। ॐ अनुग्रहदायै नमः। ॐ पञ्चकृत्यपरायणायै नमः। ॐ भानुमण्डलमध्यस्थायै नमः। ॐ भगवत्यै नमः। ॐ पद्मनाभसहोदर्यै नमः। ॐ उन्मेषनिमिषोत्पन्न विपन्न भुवनावल्यै नमः। ॐ सहस्रशीर्षवदनायै नमः। ॐ सहस्राक्षे नमः। ॐ सहस्रपदे नमः। ॐ आब्रह्मकीटजनन्ये नमः। ॐ वर्णाश्रमविदायिन्ये नमः। ॐ निजाज्ञारूपनिगमायै नमः। ॐ पुण्यापुण्यफलप्रदायै नमः। ॐ श्रुतिसीमन्तसिन्दूरीकृतपादाब्जधूलिकायै नमः। ॐ सकलागमसन्दोहशुक्तिसम्पुटमौक्तिकायै नमः। ॐ पुरुषार्थप्रदायै नमः। ॐ पूर्णायै नमः। ॐ भोगिन्यै नमः। ॐ वनिष्ये ॐ अम्बिकायै नमः। ॐ अनादिनिधनायै नमः। ॐ नामः ॐ नादरूपायै नमः। ॐ नामरूपविवर्जितायै नमः। नमः। ॐ ध्येयोपादेयवर्जितायै नमः। ॐ राजराजार्चितायै नमः। ॐ राज्ञै नमः। ॐ रम्यायै नमः। ॐ राजीवलोचनायै नमः। ॐ रञ्जै नमः। ॐ रणत्किङ्किणमेखलायै नमः। आवाज ॐ नमः। रामायै नमः। कामकलप्रियायै ॐ कल्याणे नमः। ॐ जगतीकन्दायै नमः। ॐ करुणाससागरायै नमः। ॐ वह्निमण्डलवासिन्ये नमः। ॐ भक्तिमत्कल्पलतिकायै नमः। ॐ पशुपाशविमोचन्यै नमः। ॐ संवृताशेषाखण्डायै नमः। ॐ सदाचारप्रवर्तिकायै नमः। ॐ तापत्रयाग्निसन्तप्तसमाह्लादनचन्द्रिकायै नमः। ॐ तरुण्यै नमः। ॐ तापसाराध्यायै नमः। ॐ तनुमध्यायै नमः। ॐ तमोपहायै नमः। ॐ चित्ते नमः। ॐ तत्पदलक्षार्थायै नमः। ॐ चिदेकरसरूपिण्यै नमः। ॐ स्वात्मानन्दलवीभूतब्रह्मध्यानन्दसन्तत्यै नमः। ॐ परायै नमः। ओम प्रत्यक्षितिरूपायै नमः। ओम पश्यन्त्यै नमः। ओम परदेवतायै नमः। ओम मध्यमायै नमः। ओम वैखरीरूपायै नमः। ओम भक्तमानसहंसिकायै नमः। ओम कामेश्वर प्राणनाड्यै नमः। ओम घृतज्ञायै नमः। ओम कामपूजितायै नमः। ओम शृङ्गाररससम्पूर्णायै नमः। ओम जयायै नमः। ओम जालन्धरस्थितायै नमः। ओम ओड्याणपीठनिलयायै नमः। ओम बिन्दुमण्डलवासिन्यै नमः। ओम रहोयागक्रमाराध्यायै नमः। ओम रहस्तर्पणतर्पितायै नमः। ओम सद्यप्रसादिन्यै नमः। ओम विश्वसाक्षिण्यै नमः। ओम साक्षिवर्जितायै नमः। ओम षडङ्गदेवतायुक्तायै नमः। ओम षड्गुण्यपरिपूरितायै नमः। ओम नित्यक्लिन्नायै नमः। ओम निरुपमायै नमः। ओम निर्वाणसुखदायिन्यै नमः। ओम नित्याषोडशिकारूपायै नमः। ओम श्रीकण्ठार्धशरीरिण्ये नमः। ओम प्रभावत्यै नमः। ओम प्रभारूपायै नमः। ओम प्रसिद्धायै नमः। ओम परमेश्वर्यै नमः। ओम मूलप्रकृत्यै नमः। ओम अव्यक्तायै नमः। ओम व्यक्ताव्यक्तस्वरूपिण्यै नमः। ओम व्यापिन्यै नमः। ओम विविधाकारायै नमः। ओम विद्याविद्यास्वरूपिण्यै नमः। ओम महाकामेशनयनकुमुदाह्लादकौमुद्यै नमः। ओम भक्तहार्दतमो भेदभानुमद्भानुसन्तत्यै नमः। ओम शिवदूत्यै नमः। ओम शिवाराध्यायै नमः। ओम शिवमूर्त्यै नमः। ओम शिवङ्कर्यै नमः। ओम शिवप्रियायै नमः। ओम शिवपरायै नमः। ओम शिष्टेष्टायै नमः। ओम शिष्टपूजितायै नमः। ओम अप्रमेयायै नमः। ओम स्वप्रकाशायै नमः। ओम वाक्मनोवाचामगोचरायै नमः। ओम चिक्चक्ते नमः। ओम चेतनारूपायै नमः। ओम जडशक्त्यै नमः। ओम जडात्मिकायै नमः। ओम गायत्र्यै नमः। ओम व्याहत्यै नमः। ओम सन्ध्यायै नमः। ओम द्विजवृन्द निषेवितायै नमः। ओम तद्वासनायै नमः। ओम तस्मै नमः। ओम तुभ्यं नमः। ओम अयै नमः। ओम पञ्चकोशान्तरस्थितायै नमः। ओम निस्सीम महिम्ने। ओम नित्ययौवनायै नमः। ओम मदशालिन्यै नमः। ओम मदघूर्णितरक्ताक्षै नमः। ओम मदपाटलगण्डभुवे नमः। ओम चन्दनद्रवदिक्ताङ्ग्यै नमः। ओम क्राम्बेयकुसुमप्रियायै नमः। ओम कुशलायै नमः। ओम कोमलाकारायै नमः। ओम कुरुकुल्लायै नमः। ओम कुलेश्वर्यै नमः। ओम कुलकुण्डालयायै नमः। ओम कौलमार्गतत्परसेवितायै नमः। ओम कुमारगणनाथाम्भायै नमः। ओम तुष्टे नमः। ओम पुष्टे नमः। ओम मध्यै नमः। ओम धृत्यै नमः। ओम शान्त्यै नमः। ओम स्वस्तिमते नमः। ओम कान्त्यै नमः। ओम नन्दिन्यै नमः। ओम विघ्ननाशिन्यै नमः। ओम तेजोवत्यै नमः। ओम त्रिनयनायै नमः। ओम लोलाक्षी कामरूपिण्यै नमः। ओम मालिन्यै नमः। ओम हंसिन्यै नमः। ओम मात्रे नमः। ओम मलयाचलवासिन्यै नमः। ओम सुमुख्यै नमः। ओम नलिन्यै नमः। ओम सुब्रुवे नमः। ओम शोभनायै नमः। ओम सुरनायिकायै नमः। ओम कालकण्ठे नमः। ओम कान्तिमते नमः। ओम शोभिणे नमः। ओम सूक्ष्मरूपिण्यै नमः। ओम वज्रेश्वर्यै नमः। ओम वामदेवे नमः। ओम वयोवस्था विवर्जितायै नमः। ओम सिद्धेश्वर्यै नमः। ओम सिद्धविद्यायै नमः। ओम सिद्धमात्रे नमः। ओम यशस्विन्यै नमः। ओम विशुद्धचक्रनिलयायै नमः। ओम आरक्तवर्णायै नमः। ओम त्रिलोचनायै नमः। ॐ खट्वाङ्गादिप्रहरणायै नमः। ॐ वदनैकसमन्वितायै नमः। ॐ पायसान्नप्रियायै नमः। ॐ तत्स्थायै नमः। ॐ पशुलोकभयङ्कर्यै नमः। ॐ अमृतादिमहाशक्तिसंवृतायै नमः। ॐ श्यामाभायै नमः। ॐ वदनद्वयायै नमः। ॐ दंष्ट्रोज्ज्वलायै नमः। ॐ अक्षमालाधिधरायै नमः। ॐ रुधिरस्थितायै नमः। ॐ कालरात्र्यादिशक्तौघव्रतायै नमः। ॐ स्निग्धौदनप्रियायै नमः। ॐ महावीरेन्द्रवरदायै नमः। ॐ राकिण्यम्बास्वरूपिण्यै नमः। ॐ मणिपूराब्जनिलयायै नमः। ॐ वज्रादिकायुधोपेतायै नमः। ॐ डामर्यादिभिरावृतायै नमः। ॐ रक्तवर्णायै नमः। ॐ मांसनिष्ठायै नमः। ॐ गूढान्नप्रीतमानसायै नमः। ॐ समस्तभक्तसुखदायै नमः। ॐ लाकिण्यम्बास्वरूपिण्यै नमः। ॐ स्वादिष्टानां भुजगतायै नमः। ॐ चतुर्वक्त्रमनोहरायै नमः। काही 2 मिनिटं पाणी काय प्यायचं असलं तर जेवण घ्यायचं जेवण. हो ॐ शूलाध्यायुध संपन्नायै नमः। ॐ पीतवर्णायै नमः। ॐ अतिगर्वितायै नमः। ॐ मेधोनिष्ठायै नमः। ॐ मधुप्रीतायै नमः। ॐ बन्दिन्यादिसमन्वितायै नमः। ॐ दद्दन्नासक्तहृदयायै नमः। ॐ काकिनीरूपधारिण्यै नमः। ॐ मूलाधाराम्बुजारूढायै नमः। ॐ पञ्चवक्त्रायै नमः। ॐ अस्थिसंस्थितायै नमः। ॐ अङ्कुशादिप्रहरणायै नमः। ॐ वरदादिनिषेवितायै नमः। ॐ मुग्धौदनासक्तचित्तायै नमः। ॐ साकिण्यम्बास्वरूपिण्यै नमः। ॐ आज्ञाचक्राब्जनिलयायै नमः। ॐ शुक्लवर्णायै नमः। ॐ षडाननायै नमः। ॐ मज्जासंस्थायै नमः। ॐ हंसवती मुख्यशक्तिसमन्वितायै नमः। ॐ हरिद्रानेकरसिकायै नमः। ॐ हाकिनीरूपधारिण्यै नमः। ॐ सहस्रदलपद्मस्थायै नमः। ॐ सर्ववर्णोपशोभितायै नमः। ॐ सर्वायुधधरायै नमः। ॐ शुक्लसंस्थितायै नमः। ॐ सर्वतोमुख्यै नमः। ॐ सर्वौदनप्रीतचित्तायै नमः। ॐ याकिन्यम्बास्वरूपिण्यै नमः। ॐ स्वाहायै नमः। ॐ स्वदायै नमः। ॐ अमत्यै नमः। ॐ मेधायै नमः। ॐ श्रुते नमः। ॐ श्रुते नमः। ॐ अनुत्तमायै नमः। ॐ पुण्यकीर्तये नमः। ॐ पुण्यलभ्यायै नमः। ॐ पुण्यश्रवणकीर्तनायै नमः। ॐ पुलोमजार्थितायै नमः। ॐ बन्धमोचन्यै नमः। ॐ बन्धुराकलारालकायै नमः। ॐ विमर्शरूपिण्यै नमः। ॐ विद्यायै नमः। ॐ वियदादिजगत्प्रसवे नमः। ॐ सर्वमृत्युनिवारिण्यै नमः। ॐ अग्रगण्यायै नमः। अग्रगण्यायै नमः। ॐ अचिन्त्यरूपायै नमः। ॐ कलिकल्मषनाशिन्यै नमः। ॐ कात्यायन्यै नमः। ॐ कालहन्त्रे नमः। ॐ कमलाक्षनिषेवितायै नमः। ताम्बूलपूरित मुखे नमः। ॐ दाडिमी कुसुम प्रभाये नमः। ॐ मृगाख्ये नमः। ॐ मोहिन्ये नमः। ॐ मुख्याये नमः। ॐ मृडान्ये नमः। ॐ मित्ररूपिण्ये नमः। ॐ नित्यतृप्ताये नमः। ॐ भक्तनिधये नमः। ॐ नियन्त्रे नमः। ॐ निखिलेश्वर्यै नमः। ॐ मैत्रादिवासनालभ्यायै नमः। ॐ महाप्रलय साक्षिण्ये नमः। ॐ पराशक्त्यै नमः। ॐ पराय नमः। ॐ प्रज्ञानघनरूपिण्ये नमः। ॐ माद्विपानालसायै नमः। ॐ मत्तायै नमः। ॐ मतकवर्णिने नमः। ॐ महाकैलासनिलयायै नमः। ॐ मृणालमृदुदोर्लतायै नमः। ॐ महनीयायै नमः। ॐ दयामूर्त्यै नमः। ॐ महासाम्राज्यशालिन्यै नमः। ॐ आत्मविद्यायै नमः। ॐ महाविद्यायै नमः। ॐ श्रीविद्यायै नमः। ॐ कामसेवितायै नमः। ॐ श्री षोडशाक्षरी विद्यायै नमः। ॐ त्रिकूटायै नमः। ॐ कामकोटिकायै नमः। ॐ कटाक्षकिङ्करी पूतकमलाकोटिसेवितायै नमः। ॐ शिरस्थितायै नमः। ॐ चन्द्रनिभायै नमः। ॐ भालस्थायै नमः। ॐ इन्द्रधनुत्प्रभायै नमः। ॐ हृदयस्थायै नमः। ॐ रविप्रत्यायै नमः। ॐ त्रिकोणान्तरदीपिकायै नमः। ॐ दाक्षायण्यै नमः। ॐ दैत्यहन्त्रे नमः। ॐ दक्षयज्ञविनाशिन्यै नमः। ॐ दरान्दोलितदीर्घाक्षे नमः। ॐ दरहासोज्ज्वलन्मुख्यै नमः। ॐ गुरुमूर्तये नमः। ॐ गुणनिधये नमः। ॐ गोमात्रे नमः। ॐ गुहजन्मभुवे नमः। ॐ देवेशे नमः। ॐ दण्डनीतिस्थायै नमः। ॐ दहराकाशरूपिण्ये नमः। ॐ प्रतिप्रमुख्यराकान्ततिथिमण्डलपूजितायै नमः। ॐ कलात्मिकायै नमः। ॐ कलानाथायै नमः। ॐ काव्यालापविनोदिन्यै नमः। ॐ सचामरमावाणि सव्यदिक् दक्षिणसेवितायै नमः। ॐ आदिशक्त्यै नमः। ॐ अमेयायै नमः। ॐ आत्मने नमः। ॐ परमायै नमः। ॐ पावनाकृतये नमः। ॐ अनेककोटिब्रह्माण्डजनन्ये नमः। ॐ दिव्यविग्रहायै नमः। ॐ क्लीङ्कार्यै नमः। ॐ केवलायै नमः। ॐ गुह्यायै नमः। ॐ कैवल्यपददायिन्ये नमः। ॐ त्रिपुरायै नमः। ॐ त्रिजग्वन्द्यायै नमः। ॐ त्रिमूर्त्यै नमः। ॐ त्रिदशेश्वर्यै नमः। ॐ त्यक्षर्यै नमः। ॐ दिव्यगन्धाढ्यायै नमः। ॐ सिन्दूरतिलकाञ्चितायै नमः। ॐ उमायै नमः। ॐ शैलेन्द्रतनयायै नमः। ॐ गौरे नमः। ॐ गन्धर्वसेवितायै नमः। ॐ विश्वगर्भायै नमः। ॐ वरदायै नमः। ॐ वागदीश्वर्यै नमः। ॐ ध्यानगम्यायै नमः। ॐ अपरिच्छेद्यायै नमः। ॐ ज्ञानदायै नमः। ॐ ज्ञानविग्रहायै नमः। ॐ सर्ववेदान्तसंवेद्यायै नमः। ॐ सत्यानन्दस्वरूपिण्ये नमः। ॐ लोपामुद्रार्चितायै नमः। ॐ लीलाकृतब्रह्माण्डमण्डलायै नमः। ॐ अदृश्यायै नमः। ॐ दृश्यरहितायै नमः। ॐ विज्ञात्रे नमः। ॐ वेदवर्जितायै नमः। ॐ योगिन्ये नमः। ॐ योगदायै नमः। ॐ योग्यायै नमः। थांबा एक मिनिट वाटल्यास हरकत नाही. ओम युगंधराय नमः। ओम इच्छाशक्ति ज्ञानशक्ति क्रियाशक्ति स्वरूपिण्ये नमः। ओम सर्वाधाराय नमः। ओम सुप्रतिष्ठाय नमः। ओम सहस्रद्रोपभारिण्ये नमः। ओम अष्टमूर्ते नमः। ओम अजाजेत्रे नमः। ओम लोकयात्रा विदायिन्ये नमः। ओम एकाकिन्ये नमः। ओम भूमरूपाय नमः। ओम निर्द्वैताय नमः। ओम द्वैतवर्जिताय नमः। ओम अन्नदाय नमः। ओम वसुदाय नमः। ओम वृद्धाय नमः। ओम ब्रह्मात्मैक स्वरूपिण्ये नमः। ओम बृहत्ये नमः। ओम ब्राह्मण्ये नमः। ओम ब्राह्म्यै नमः। ओम ब्रह्मानंदाय नमः। ओम बलिप्रियाय नमः। ओम भाषारूपाय नमः। ओम बृहत्सेनाय नमः। ओम भावाभाव विवर्जिताय नमः। ओम सुखाराध्याय नमः। ओम शुभकर्ये नमः। ओम शोभनासुरभागत्ये नमः। ओम राजराजेश्वर्ये नमः। ओम राजदायिन्ये नमः। ओम राज्यवल्लभाय नमः। ओम राजात्मकाय नमः। ओम राजपीठ निवेशित निजाशिताय नमः। ओम राज्यलक्ष्मी नमः। ओम घोषनाथाय नमः। ओम चतुरंग बलेश्वर्ये नमः। ओम साम्राज्यदायिन्ये नमः। ओम सत्यसंधाय नमः। ओम सागर मेखलाय नमः। ओम दीक्षिताय नमः। ओम दैत्यशमन्ये नमः। ओम सर्वलोकवशङ्कर्ये नमः। ओम सर्वार्थदात्रे नमः। ओम सावित्रे नमः। ओम सच्चिदानन्दरूपिण्ये नमः। ओम देशकालपरिच्छिन्नाय नमः। ओम सर्वगाये नमः। ओम सर्वमोहिन्ये नमः। ओम सरस्वत्ये नमः। ओम शास्त्रमये नमः। ओम गुहाम्बाये नमः। ओम गुह्यरूपिण्ये नमः। ओम सर्वोपाधि विनिर्मुक्ताय नमः। ओम सदाशिवपतिव्रताय नमः। ओम संप्रदायेश्वर्ये नमः। ओम साधवे नमः। ओम यै नमः। ओम गुरुमण्डलरूपिण्ये नमः। ओम कुलोत्तीर्णाय नमः। ओम भगाराध्याय नमः। ओम मायाय नमः। ओम मधुमत्यै नमः। ओम मय्यै नमः। ओम गणाम्बायै नमः। ओम गुह्यकाराध्यायै नमः। ओम कोमलांगाय नमः। ओम गुरुप्रियाय नमः। ओम स्वतंत्राय नमः। ओम सर्वतंत्रेश्वरे नमः। ओम दक्षिणामूर्तिरूपिण्ये नमः। ओम सनकादि समाराध्याय नमः। ओम शिवज्ञानप्रदायिन्ये नमः। ओम चित्कलाय नमः। ओम आनंदकलिकाय नमः। ओम प्रेमरूपाय नमः। ओम प्रियंकर्ये नमः। ओम नाम पारायण प्रीताय नमः। ओम नंदी विद्याय नमः। ओम नटेश्वर्ये नमः। ओम मिथ्या जगदधिष्ठानाय नमः। ओम मुक्तिदाय नमः। ओम मुक्तिरूपिण्ये नमः। ओम लास्यप्रियाय नमः। ओम लयकर्त्रे नमः। ओम लज्जाय नमः। ओम रम्भादिवन्दिताय नमः। ओम भवदावसुधावर्ण्ये नमः। ओम पापारण्यदवानलाय नमः। ओम दौर्भाग्यतूलवातुलाय नमः। ओम जराद्वान्तविप्रभाय नमः। ओम भाग्याब्धिचन्द्रिकाय नमः। ओम भक्तचित्तकेकिनी गणानाय नमः। ओम रोगपर्वतदम्बोल वे नमः। ओम मृत्युदारुकुटारिकाय नमः। ओम महेश्वर्ये नमः। ओम महाकाले नमः। ओम महाग्रासाय नमः। ओम महाशनाय नमः। ओम अपर्णाय नमः। ओम चंडिकाय नमः। ओम चंडमुंडासुरनिषोधिन्ये नमः। ओम क्षराक्षरात्मिकाय नमः। ओम सर्वलोकेश्वर्ये नमः। ओम विश्वधारिण्ये नमः। ओम त्रिवर्गदात्रे नमः। ओम सुभगाय नमः। ओम त्र्यंबकाय नमः। ओम त्रिगुणात्मिकाय नमः। ओम स्वर्गापवर्गदाय नमः। ओम शुद्धाय नमः। ओम जपापुष्पनिभाकृत्ये नमः। ओम भोजोवत्ये नमः। ओम द्युतिधराय नमः। ओम यज्ञरूपाय नमः। ओम यज्ञव्रताय नमः। ओम दुराराध्याय नमः। ओम दुरादर्शाय नमः। ओम पाटली कुसुमप्रियाय नमः। ओम महत्ये नमः। ओम मेरु निलयायै नमः। ॐ मन्दारकुसुमप्रियायै नमः। ॐ वीराराध्यायै नमः। विराड्रूपायै नमः। विरजसे नमः। ॐ विश्वतोमुखे नमः। ॐ प्रत्यग्रूपायै नमः। ॐ पराकाशायै नमः। ॐ प्राणदायै नमः। ॐ प्राणरूपिण्ये नमः। ॐ मार्तण्डभैरवाराध्यायै नमः। ॐ मन्त्रेण्यस्तराज्यधुरे नमः। ॐ त्रिपुरेश्वर्यै नमः। ॐ जयत्सेनाय नमः। ॐ निस्त्रेगुण्याय नमः। ॐ परापराय नमः। ॐ सत्यज्ञानानन्दरूपाय नमः। ॐ सामरस्य परायणाय नमः। ॐ कपर्दिन्ये नमः। ॐ कलामालाय नमः। ॐ कामदुगे नमः। ॐ कामरूपिण्ये नमः। ॐ कलानिधये नमः। ॐ काम्यकलाय नमः। ॐ रसज्ञाय नमः। ॐ रससेवदये नमः। ॐ पुष्टाय नमः। ॐ पुरातनाय नमः। ॐ पूजये नमः। ॐ पुष्कराय नमः। ॐ पुष्करेक्षणाय नमः। ॐ परञ्ज्योतिषे नमः। ॐ परन्धाम्ने नमः। ॐ परमाणवे नमः। ॐ परात्पराय नमः। ॐ पाशहस्ताय नमः। ॐ पाशहन्त्रे नमः। ॐ परमन्त्रविभेदिन्ये नमः। ॐ मूर्ताय नमः। ॐ अमूर्ताय नमः। ॐ अनित्यतृप्ताय नमः। ॐ मुनिमानसहंसिकाय नमः। ॐ सत्यव्रताय नमः। ॐ सत्यरूपाय नमः। ॐ सर्वान्तर्यामिन्ये नमः। ॐ सत्त्वे नमः। ॐ ब्रह्मणे नमः। ब्रह्माण्ये नमः। ॐ ब्रह्मणे नमः। ॐ जनन्ये नमः। ॐ बहुरूपाय नमः। ॐ बहुधार्चिताय नमः। ॐ प्रसवित्रे नमः। ॐ प्रचण्डाय नमः। ॐ अज्ञाय नमः। ॐ प्रतिष्ठाय नमः। ॐ प्रकटाकृत्ये नमः। ॐ प्राणेश्वर्ये नमः। ॐ प्राणदात्रे नमः। ॐ पञ्चाशत्पीठरूपिण्ये नमः। ॐ विशृङ्खलाय नमः। ॐ विविक्तस्थाय नमः। ॐ वीरमात्रे नमः। ॐ वियत्प्रसवे नमः। ॐ मुकुन्दाय नमः। ॐ मुक्तिनिलयाय नमः। ॐ मूलविग्रहाय नमः। ॐ भावज्ञाय नमः। ॐ भवरोगघ्ने नमः। ॐ भवचक्रप्रवर्तिन्ये नमः। ॐ छन्दसाराय नमः। ॐ शास्त्रसाराय नमः। ॐ मन्त्रसाराय नमः। ॐ तनोदर्यै नमः। ॐ उदारकीर्ते नमः। ॐ उद्धाम वैभवाय नमः। ॐ वर्णरूपिण्ये नमः। ॐ जन्म मृत्युजरातप्तजन विश्रान्तिदायिन्ये नमः। ॐ सर्वोपनिषदुद्युष्टाय नमः। ॐ शान्तातीतकलात्मिकाय नमः। ॐ गम्भीराय नमः। ॐ गगनान्तकाय नमः। ॐ गर्विताय नमः। ॐ कामलोलुपाय नमः। ॐ कल्पनारहिताय नमः। ॐ काष्ठाय नमः। ॐ अकान्तकाय नमः। ॐ कान्तार्धविग्रहाय नमः। ॐ कार्यकारणनिर्मुक्ताय नमः। ॐ कामकेलितरङ्गिताय नमः। ॐ कनत्कनकताटङ्काय नमः। ॐ मूलविग्रहाय नमः। ॐ प्रजाय नमः। ॐ क्षय विनिर्मुक्ताय नमः। ॐ मुग्धाय नमः। ॐ क्षिप्रप्रसादिन्यै नमः। ॐ अन्तर्मुखसमाराध्याय नमः। ॐ बहिर्मुखसुदुर्लभाय नमः। ॐ त्रये नमः। ॐ त्रिवर्गनिलयाय नमः। ॐ त्रिस्ताय नमः। ॐ त्रिपुरमालिन्ये नमः। ॐ निरामयाय नमः। ॐ निरालम्बाय नमः। ॐ स्वात्मारामाय नमः। ॐ सुदासत्ये नमः। ॐ संसारपङ्कनिर्मग्नसमुद्धरणपण्डिताय नमः। ॐ यज्ञप्रियाय नमः। ॐ यज्ञकर्त्रे नमः। ॐ यजमानस्वरूपिण्ये नमः। ॐ धर्माधाराय नमः। ॐ धनाध्यक्षाय नमः। ॐ धनधान्यविवर्धिन्यै नमः। ॐ विप्रप्रियाय नमः। ॐ विप्ररूपाय नमः। ॐ विश्वभ्रमणकारिण्ये नमः। ॐ विश्वग्रासाय नमः। ॐ विद्रुमाभाय नमः। ॐ वैष्णव्यै नमः। ॐ विष्णुरूपिण्ये नमः। ॐ अयोन्यै नमः। ॐ योनिनिलयाय नमः। ॐ कूटस्थाय नमः। ॐ कुलरूपिण्ये नमः। ॐ वीरगोष्ठिप्रियाय नमः। ॐ वीराय नमः। ॐ नैष्कर्म्याय नमः। ॐ नादरूपिण्ये नमः। ॐ विज्ञानकलनाय नमः। ॐ ॐ कल्यायै नमः। ॐ विदग्धायै नमः। ॐ बैन्दवासनायै नमः। ॐ तत्त्वाधिकायै नमः। ॐ तत्त्वमय्यै नमः। ॐ तत्त्वमर्थस्वरूपिण्यै नमः। ॐ सामगानप्रियायै नमः। ॐ सौम्यायै नमः। ॐ सदाशिवकुटुम्बिन्यै नमः। ॐ सर्वापसर्वमार्गस्थायै नमः। ॐ सर्वापद्विनिवारिण्यै नमः। ॐ स्वस्थायै नमः। ॐ स्वभावमधुरायै नमः। ॐ धीरायै नमः। ॐ धीरसमर्चितायै नमः। ॐ चैतन्याग्रसमाराध्यायै नमः। ॐ चैतन्यकुसुमप्रियायै नमः। ॐ सदोदितायै नमः। ॐ सदा तुष्टायै नमः। ॐ तरुणादित्यपाटिलायै नमः। ॐ दक्षिणाराध्यायै नमः। ॐ दरस्मेरमुकाम्बुजायै नमः। ॐ कौलिनी केवलायै नमः। ॐ अनर्घ्यकैवल्यपददायिन्यै नमः। ॐ श्रोतप्रियायै नमः। ॐ स्तुतिप्रियमत्यै नमः। ॐ श्रुतिसंस्तुतवैभवायै नमः। ॐ मनस्विन्यै नमः। ॐ मानवत्यै नमः। ॐ महेशे नमः। ॐ मङ्गलाकृत्यै नमः। ॐ विश्वमात्रे नमः। ॐ जगद्धात्रे नमः। ॐ विशालाक्षे नमः। ॐ विरागिण्यै नमः। ॐ प्रगल्भायै नमः। ॐ पराम्बोधारायै नमः। ॐ परामोदायै नमः। ॐ मनोमये नमः। ॐ व्योमकेशे नमः। ॐ विमानस्थायै नमः। ॐ वज्रिण्यै नमः। ॐ वामकेश्वर्यै नमः। ॐ पञ्चयज्ञप्रियायै नमः। ॐ पञ्चप्रेतमञ्चादिशायिन्यै नमः। ॐ पञ्चम्यै नमः। ॐ पञ्चभूतेष्टे नमः। ॐ पञ्चसङ्ख्योपचारिण्यै नमः। ॐ शाश्वत्यै नमः। ॐ शाश्वतैश्वर्यायै नमः। ॐ शर्मदायै नमः। ॐ शम्भुमोहिन्यै नमः। ॐ धरायै नमः। ॐ धरासुतायै नमः। ॐ लोकातीतायै नमः। ॐ गुणातीतायै नमः। ॐ सर्वातीतायै नमः। ॐ शमात्मे नमः। ॐ बन्दूककुसुमप्रलीला विनोदिन्यै नमः। ॐ सुमङ्गल्यै नमः। ॐ सुखकर्त्यै नमः। ॐ सुवेषाढ्याध्यायै नमः। ॐ सुवासिन्यै नमः। ॐ सुवासिन्यर्चनप्रीतायै नमः। ॐ अशोभनायै नमः। ॐ शुद्धमानसायै नमः। ॐ बिन्दुतर्पणसन्तुष्टायै नमः। ॐ पूर्वजायै नमः। ॐ त्रिपुराम्बिकायै नमः। ॐ दशमुद्रासमाराध्यायै नमः। ॐ त्रिपुरा शिवशङ्कर्यै नमः। ॐ ज्ञानमुद्रायै नमः। ॐ ज्ञानगम्यायै नमः। ॐ ज्ञानज्ञेयस्वरूपिण्यै नमः। ॐ योनिमुद्रायै नमः। ॐ त्रिकण्ठेश्वरै नमः। ॐ त्रिगुणायै नमः। ॐ अम्बायै नमः। ॐ त्रिकोणागायै नमः। ॐ अनगायै नमः। ॐ अद्भुतचारित्रायै नमः। ॐ वाञ्छितार्थप्रदायिन्यै नमः। ॐ अभ्यासातिशय शयज्ञातायै नमः। ॐ षड्वातीतरूपिण्यै नमः। ॐ अव्याजकरुणामूर्त्यै नमः। ॐ अज्ञानध्वान्तदीपिकायै नमः। ॐ आबालगोपविदितायै नमः। ॐ सर्वानुल्यङ्घशासनायै नमः। ॐ श्रीचक्रराजनिलयायै नमः। ॐ श्रीमत्त्रिपुरसुन्दर्यै नमः। ॐ श्री शिवायै नमः। ॐ श्री शिवशक्त्यैकरूपिण्यै नमः। ॐ ऐं ह्रीं श्रीं ललिताम्बिकायै नमः। इति श्री ललिता सहस्रनाम नामावली समाप्तः। काही हजार नाम संपले। मध्ये थोडस डिस्टर्ब झाली। चालतं ताई, काही हरकत नाही। लावू नका आरती। हो, आरती देव जय मंगलमूर्ति विनोदराजमूर्ति दर्शन मात्रे। जय देव जय जय देव जय मंगलमूर्ती राजमूर्ती दर्शन मात्र मानव स्वप्ने कामोना पूर्ती जय देव देव जय देव लंबोदर पीतांबर पणिधर वंदना संकटे पावावे निर्वाणी रक्षामि सुरवरद। जय देव जय देव जय मंगलमूर्ती ओ श्रीराजमूर्ती दर्शन मात्रे मानव कामना कामना पूर्ती जय देव जय जय चरणी सागागरिया कुकुळ वाजती टाका टिंग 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 नाचे गणपती शंकर पार्वती कौतुक पाहाती लाडू मोदक घेऊन संतुष्ट होती जय देव जय मंगलमूर्ती ओ श्रीराजमूर्ती दर्शन मात्रे मान सौम्य मात्रे मान कामना पूर्ती जय देव जय देव। झालं. देवीची आरती, पहिली आरती सुनीताताई म्हणा. अश्विन शुद्ध म्हणायची ना ताई? दुर्गे कुमारी नाही, अश्विन शुद्ध. हा, अश्विन शुद्ध पक्ष अंबाबाई श्री सिंहासनी हो प्रतिपदे पासो निघात स्थापना करुणी हो मूळ मंत्र जप करुणी भौतिक रक्षा ठेवणी हो ब्रह्मा विष्णू रुद्र आईचे पूजन करीती हो उदो बोला उदो अंबाबाई माऊलिता हो उदो तारे गरजती काय वर्णू महिमा तिचा हो उदो बोला उदो। द्वितीयेचे दिवशी मिळती 64 योगिनी हो सकळामध्ये श्रेष्ठ परशुरामाची जननी हो कस्तुरी मळवट भांगी सेंदूर वारुणी हो उदकार गरजती सकळ चामुंडा मिळुनी हो उदो बोला उदो। तृतीयेचे दिवशी अंबे शृंगार मांडिला हो मळवट पातळ चोळी कंठी हार मुक्ता फळा हो कंठीचे पदके कासे पीतांबर पिवळा हो अष्टभुजा मिरविती अंबे सुंदर दिसे लिला हो उदो बोला उदो। चतुर्थीचे दिवशी विश्वव्यापक जननी हो उपासका पाहसी अंबे प्रसन्न अंतःकरणी हो पूर्ण कृपे पाहसी जगन्माते मनमोहिनी हो भक्तांचे माऊली सुरते येती लोटांगणी हो उदो बोला उदो। पंचमीचे दिवशी व्रत उपांग ललिता हो अर्धपाद्य पूजने तुझला भवानी स्तविती हो रात्रीचे समयी करीती जागरण हरी कथा हो आनंदे प्रेम ते आले सद्भावे क्रीडता हो उदो बोला उदो। षष्टीचे दिवशी भक्त आनंद वर्तला हो घेऊन पिवट्या हस्ती हर्षे गोंधळ घातला हो कवडी एक अर्पिता रेशी हार मुक्ता फळा हो जोगवा मागता प्रसन्न झाली भक्ता कुळा हो उदो बोला उदो। सप्तमीचे दिवशी सप्तशृंग गडावरी हो तेथे तू नांदसी भोवती पुष्पे नाना परी हो जाई जुई शेवंती पूजारी किली भारवी हो भक्त संकटी पडता झेलून घेशी वरचे वरी हो उदो बोला उदो। नवमीचे दिवशी नवा दिवसाचे पारणे हो सप्तशतीचा जप होम हवन करुणी हो सर्वसान्य नैवेद्यासी अर्प्यली भोजने हो आचार्य ब्राह्मणा तृप्त केले जगदंबेने हो उदो बोला उदो। दशमीचे दिवशी अंबानी गे शिवलंगनी हो सिंहारूढ होऊनी करी शस्त्रे त्वा घेऊनी हो शुंभनी शुंभा अधिक राक्षसा किती मारी शिरणी हो विप्रा रामदास आश्रय दिला तव चरणी हो उदो बोला उदो अंबाबाई माऊलीचा हो उदो कारे गणपती काय महिमा वर्णू तिचा हो उदो बोला उदो। चलते दशमीच्या दिवशी हा शिल्पाताई तिसरी आरती घ्या. मंगलाताई एक आरती. कोणती म्हणायची? लोलो लागला म्हणू का ताई मी? हा म्हणा. लोलो लागला आंबेचा भेदा भेद कैचा आला कंटाळा विषयाचा धंदा मुळ माईचा लोलो लागला प्रपंच हा खोटा मृग पाणी घोडे फिरतो प्राणी कन्या सुखधारा धन माझे मिथ्या वदतो वाणी अंती नेती रहे यमदूत नये संगे कोणी निर्गुण रेणुका कुळदेवी जपतो मी निर्वाणी लोलो लागला पंचभूताचा अधिकार केला ते सर्वर नयनी देखिला आकार अवघा तो ईश्वर नाही सुख दुःख देहाला कैसा अहंकार पाहे परमात्मा तो ध्यानी भासे शून्याकार लोलो लागला ध्याता मुद्राही उन्मनी जागे अनुसंधानी निद्रा लागली अभिजानी चेता निरंजनी दिला वर्णिता स्वरूपाची शिनली चैतवाणी देखिली भवानी जननी त्रैलोक्य पावनी लोलो लागला गोंधळ घालीन मी अंबेचा गोशानु हाताचा ड्युट्या उजळून या सदोदित पोट चैतन्याचा ओम सोहम जो बोले चाळी वाचा लोलो लागला पाहता मूळपीठ पर्वत सकळामध्ये श्रेष्ठ जेथे जगदंबा जोगे गोपे भट जेथे मोहाळे पाणी लोट तेथे ताना झाला ब्रह्मानिष्ठ लोलो लागला अंबेचा भेदा भेद कैसा कंटाळा विषयाचा धंदा गुण मायेचा लोलो लागला. ताई म्हणते उदो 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 गजगदंबे माते महालक्ष्मी आई गेली देते मानाचे आई देते मानाचे उदो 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 ग जगदंबे माते माते थोर त्रिलोकी भाग्य अश्विन मासाते अश्विन मासाते नवरात्रातील अष्टमीच्या दिनी तव घडते येणे तव घडते तांदूळ पिठीचा करीती मुखवटा भक्ती भवानी पूजा करी सुवासिनी मग मोदाये भरते मग मोदाये भरते उदो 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 जगदंबे माते महालक्ष्मी आई घेई मानाते धूप सुवासिक कोणी आणि ती घेती कलशाते घेती कलशाते कलश कुंकिला खेळ खेळी तुळशी जिम्मा फुगडीते उदो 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 जगदंबे माते उदो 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 जगदंबे माते निवास तुमचा झाला भूवरी पवित्र क्षेत्राते पवित्र क्षेत्राते पवित्रते उदो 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 जगदंबे माते जगदंबे माते महालक्ष्मी आई देते मानाते मानाते उदो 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 जगदंबे माते महालक्ष्मी आई घेई देते मानाते. ताई झालं. मंगलाताई, मंगला मोरे ताई, हा मंगला मोरे ताई म्हणा. हा मी म्हणणार आहे ना ताई. हा म्हणा ताई. म्हणू का? हा म्हणा. आरती त्रिपुर सुंदरेची अंबा माय रेणुकेची मस्तकी कुंकुमाची शोभा ललाटे शोभे मृगनाभा नाकी मौतिकांची प्रभा नृत्य करती पुढे रंभा मेळ आले योगिनीचे चरण वंदिती अंबिकेचे गाणे सुरत तुंबराचे कात्यायनी गाती येऊनी गणपती चकित सरस्वती वाणी मग कुंडली शेषाचे वाता काय मानवाचे. आरती आरती त्रिपुर सुंदरेची अंबा माय रेणुकेची ऐसा तिचा गुण महिमा नकळे योजन जन सीमा हरिहर चरण वंदी ब्रह्मा अंकी वैसवी परशुरामा। पहा ही रहाटी सृष्टीची, भक्ती जैशी असे ज्याची, कामना पूर्वी मनोरथाची, लागली आस तारी भकास दिसे आभास, गाठ मग पडली सद्गुरुची, वाट दाखवी निज चरणाची। आरती आरती त्रिपुर सुंदरेची, अंबा माय रेणुकेची। कैलासपुरी वासजीचा, अवतार धरिला रेणुकेचा, नाश शुंभाणी शुंभाचा, महिषासुरादी कपटाचा, चाल करुणी बैसली मूळ पीठी, येती सुरते तिस कोटी, करती सुमनांची वृष्टी, ब्रह्मानंदी नाव आनंदी राहे स्वच्छंदी, सीमा झाली वर्णनाची, उपमा देऊ कवनाची। आरती आरती त्रिपुर सुंदरेची, अंबा माय रेणुकेची। पिवळा पितांबर नेसे, पिवळी चोळी अंगी विलसे, लगबग लगबग धावतसे, आपुल्या भक्ता पाहतसे, यात्रा आली कार्तिकीची, अंकित झाली प्रेमळाची, गर्जना होत संबळाची, वाद्य वाजती भक्त नाचती, कीर्ती वर्णिती, करीती स्तुती अपरणेची, अपरंपार लीलातीची। आरती आरती त्रिपुर सुंदरेची, अंबा माय रेणुकेची। सत्व रज तमो गुणा, प्रसवे सावय दिगमागमा, माहेश्वराची ही उमा, विष्णूची झाली रमा, सावित्री ही विरंचीची, कांता झाली काश्यपाची, नट नाटकी शक्ती साची, हेच रेणुका त्रिभुवन नायका, सोडू नका कामना पूर्वील दासाची, चला रे भक्ती करू तेची। आरती आरती त्रिपुर सुंदरेची, अंबा माय रेणुकेची। जगदंब जगदंब भवानी जय। ते कापुराची म्हणू का? नाही, दुर्गे दुर्गट पाणी पडायची ना अजून. काही दुर्गे दुर्गट पाणी पडत. मी म्हणू का ते दुर्गे दुर्गट? एक म्हणूयात, एक म्हणते मी. महालक्ष्मीची म्हणू का? हॅलो. विपुल दया घन गरजे तव दयांबर श्री रेणुके हो, पळभर नर मोराची करुणा वाणी ही आयके हो, श्रमलिस खेळुनी नाचुनी गोंधळ घालुनी ब्रह्मांगणी हो, निजलिस कशी दीनांची चिंता सोडून अंतःकरणी हो, उठलव कर जगदंबे अंबे त्रैलोक्याची स्वामी हो, विधी हरिहर ज्ञानी पूर्ण ज्ञानी तू शहाणी हो, समर्थ परमेश्वर तू अनंत ब्रह्मांड नायिके हो, पळभर नर मोराची करुणा वाणी आयके हो, शरणागत बोलो बोलावया हो, जननी लावावया हो, परी तू जननी दीनांची सत्य की अनुभव आलो मी पावया, कळेल तैसे करी जगदरक्षी मा पालिके हो, पळभर नर मोराची करुणा वाणी आयके हो, भगवत पिडलो भारी मजला दुःख हे सोना, अजूनी अंबे तुझा करुणा काही, तारी अथवा मारी धरी चरणी मी तुझविन जनी कोणाचे पद पद पाठावे अंबिके पळभर नरमुखराती करुणा आयके ऐकुनी करुणा वाणी हृदयी प्रसन्न मुख जगदंबा अंबा प्रसन्न जाहली अजरामरवर त्याया प्रकटुनी पुढे उभी राहिली भक्तांकित अभिमानी दासाची माऊली ती निज इच्छा माते सूत्रे आलावी कौतुके हो पळभर नर मोराची वाणी आयके विपुल दया घन गरजे तव हृदयांबरी श्री रेणुके ओ पळभर नर मोराची वाणी आयके। कापुराची घेऊ आता? दुर्गे दुर्गट बारी म्हणतो ना आपण नेहमी म्हणतो ती दुर्गे दुर्गट बारी संसारी अनाथनाचे अंबे करुणा जन्म मरणाचे वारी संकट निवारी तुझैशी नाही चारी समले परंतु काही सायुवात करता पडले प्रवाही ते भक्ताला देवी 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 जय झाला देवी जय महिषासुरमर्दिनी सुरेश्वर तारक संजीवनी जय देवी जय देवी। आपली नाही, आपली नाही, अंकिताची। कापुराची म्हणू का? कापूर लावूयात सगळेजण आणि कापुराची आरती करूयात। सर्वांनी कापूर लावा। कापुराची म्हणू? हो म्हणा। कापुराची ज्योत आई लाविली, कापूर लावले। हा कापूर आई लाविली आता, आई लाविली आता, भक्ती भावे ओवाळी ते अंबिके माता, तुला रेणुके माता, भावाने भक्तीने आई दारी मी आले, तुझ्या दारी मी आले, कृपेने तुझ्याच तुझे गुण गाईले, चुकले भुलले आई क्षमाही करी, आई क्षमाही करी, अल्पसी सेवा माते मान्य ही करी, विश्वाची तू जननी ये धावूनी आता, ये धावूनी आता, दासी तव चरणासी वंदिते माता, तुला रेणुके माता, कापुराची ज्योत आई लाविली आता, आई लाविली आता, भक्ती भावे ओवाळी ते रेणुके माता, तुला अंबिके माता। झाली ताई? ग्रुपवर पाठवा। मंत्र पुष्पांजली कोणी म्हणतो? म्हणते। हरि ओम। समे कामान काम कामाय मह्यं काम भोजं स्वराज्यं वैराज्यं पारमेष्ठं महाराज्य महाधिपत्यमयं प्रचोदयात्। महालक्ष्मी च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मी प्रचोदयात्। कात्यायनी च विद्महे कन्याकुमारी च धीमहि तन्नो दुर्गा प्रचोदयात्। तत्पुरुषाय विद्महे महादेवाय तन्नो रुद्रः प्रचोदयात्। मंत्रपुष्पाञ्जलिं समर्पयामि। यानि कानि च प्रदक्षिणां पदे पदे। आता काय पुढे काय येत आहे? हो, स्तोत्र म्हणूयात आंब्यातलं. कोणी म्हणतं का? स्तोत्र म्हणायचंय का? अष्टक अष्टक. हा, अष्टक. आंबे एक करी म्हणा कोणी. आंबे एक करी अष्टक नाही ते. अंबे एक करी उदासन करी भक्तासी हाती हरी दारिद्र्य माझे हरी वरा भय करी धातू तुला अंतरी वाचा शुद्ध करी विलंबन करी पावे परे सुंदरी माते एक वरा भय करी सागरे माझा हेतु पुरे मोरे संदेश माझा जय पाप सरे कृती विसरे संचरे पूर्ण करे करे ऐसे करावे त्वरे अनाथासी अंबे नको भवसागरी साल कैसा तरू अन्यायी विही तुझे ते करू नको रेणुके दैनलागी करू मुक्ता भले कुंकुम पाटलांगी संदेह तारा निकरे भारी श्रीमूलपीठाचल चुंबिकाय तामे कबीरा शरणं प्रपद्ये सखे दुःखिताला नको दुःखो दिना बालकाला नको मोकुलो मृदा रक्षितो आपुल्या श्री भवानी ही प्रार्थना ऐकुणी कैवल्यदानी सर्वत्र सुखिनो सन्तु सर्वे सन्तु निरामया सर्वे भद्राणि पश्यन्तु मां कच्चित् दुःखमाप्नुयात्। ओम तत्सत् श्री जगदम्बा चरणारविन्दमस्तु। हरे राम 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 हरे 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 कृष्ण कृष्ण कृष्ण। पुढं मंगलाताई, मंगला मोरेताई. हॅलो ताई. हा म्हणा. मी आता जोगवा म्हणते ताई. हो जोगवाच झालं सगळं आता. हो हो. उदो बोला बोला. महालक्ष्मी अष्टक, एक मिनिट, मी महालक्ष्मी अष्टक म्हणते मग जोगवा म्हणा. श्री महालक्ष्मी अष्टक स्तोत्रम. नमस्ते तु महामाये श्रीपीठे सुरपूजिते शंख चक्र गदा हस्ते महालक्ष्मी नमस्ते. एक मिनिट. नमस्ते गरुडारूढे कोलासुरभयंकरी सर्व पाप हरे देवी महालक्ष्मी नमोस्तुते. सर्वज्ञे सर्ववरदे देवी सर्व दुष्ट भयंकरी सर्व दुःख हरे देवी महालक्ष्मी नमोस्तुते. सिद्धी बुद्धी प्रदे देवी भुक्ती मुक्ती प्रदायिनी मंत्रपुते सदा देवी महालक्ष्मी नमोस्तुते. आद्यांतरहिते देवी आद्यशक्ती महेश्वरी योगजे योग संभूते महालक्ष्मी नमोस्तुते. स्थूल सूक्ष्म महारौद्रे महाशक्ती महोदरे महापाप हरे देवी महालक्ष्मी नमोस्तुते. पद्मासनस्थिते देवी परब्रह्म स्वरूपिणी परमेश जगन्माता महालक्ष्मी नमोस्तुते. श्वेतांबरधरे देवी नानालंकार भूषिते जगत्स्थिते जगन्मातर महालक्ष्मी नमोस्तुते. महालक्ष्मी अष्टक स्तोत्र पठेत् भक्तिस्मान् नरः सर्वसिद्धिं वाप्नोति राज्यं प्राप्नोति सर्वदा. एककाले पठे नित्यं महापाप विनाशनम्। द्विकाले पठे नित्यं धनधान्यसमन्वितः। त्रिकाले पठे नित्यं महाशत्रुविनाशनं। महालक्ष्मीर्भवे नित्यं प्रसन्ना वरदा शुभा। इति श्री महालक्ष्मी स्तोत्र पाठ समाप्तः। जोगवा घेऊयात आपण। होता उदो बुला अंबा भवानीचा, उदो बुला अंबा भवानी, मागती हाय दिकोबाचा, मागती दिकोबा हाय। का होत आहे? हा बोला बोला ते म्हणा। बोला अंबा भवानीचा, मागते मी जोगवा हळदी कुंकवाचा, मागते मी जोगवा हळदी कुंकवाचा। उदो बोला अंबा भवानीचा, मागते मी जोगवा हळदी कुंकवाचा। अष्टभुजा देवी बैसे सिंहासनी, अष्टभुजा देवी बैसे सिंहासनी, काम आणि क्रोध महिषासुर मर्दिनी, काम आणि क्रोध महिषासुर मर्दिनी, मागते मी जोगवा ज्ञान वैराग्याचा, मागते मी जोगवा ज्ञान वैराग्याचा। उदो बोला अंबा भवानीचा, उदो बोला अंबा भवानीचा, मागते मी जोगवा हळदी कुंकवाचा, मागते मी जोगवा हळदी कुंकवाचा। भावभक्तीची करुणी संबळ, भावभक्तीची ही करुणी संबळ, मनोविकाराचा मी घालीते गोंधळ, मनोविकाराचा मी घालीते गोंधळ, मागते मी जोगवा मनशांतीचा, मागते मी जोगवा मनशांतीचा, मागते मी जोगवा हळदी कुंकवाचा, मागते मी जोगवा हळदी कुंकवाचा। उदो बोला अंबा भवानीचा, उदो बोला अंबा भवानीचा, मागते मी जोगवा हळदी कुंकवाचा, मागते मी जोगवा हळदी कुंकवाचा। पंचप्राणाची करुणी आरती, पंचप्राणाची करुणी आरती, शुद्ध सत्व गुण नैवेद्य अर्पिती, शुद्ध सत्व गुण नैवेद्य अर्पिती, मागते मी जोगवा कृपा प्रसादाचा, मागते मी जोगवा कृपा प्रसादाचा, आशीर्वाद देई आम्हा कृपा प्रसादाचा, आशीर्वाद देई आम्हा कृपा प्रसादाचा, मागते मी जोगवा हळदी कुंकवाचा, मागते मी जोगवा हळदी कुंकवाचा। उदो बोला अंबा भवानीचा, उदो बोला अंबा भवानीचा, मागते मी जोगवा हळदी कुंकवाचा, मागते मी जोगवा हळदी कुंकवाचा। बोल भवानी माता सदा आनंदीचा। उदो उदो। काय मी गजर म्हणू का? हॅलो, गजर म्हणू का मी? सर्वांना जय श्री कृष्ण। आपण इथे थांबूयात सगळेजण। जय श्री कृष्ण। सगळ्यांच्या सहकार्याने खूप सुंदर झालेली आहे पूजा, पण सुंदर झाली। सगळ्यात आभार मानायचे तर सुजाता ताईंचे. तुमच्यामुळे आम्हाला कळायला लागले याचा काय. विष्णू सहस्रनाम, हे ललिता सहस्रनाम खूप सुंदर म्हणलं अगदी, त्याच्यामुळे प्रश्नच नाही. आणि तुमच्या सगळ्यामुळे खूप एकदा एक वेगळा उत्साह आलेला आहे खरं सांगायचं झालं तर. छान, खूप छान वाटलं अगदी. एक सगळ्याला घेऊन तुम्ही चालायला लागला ते किती महत्वाचं आहे. चालेल, खूप छान, थांबूयात आपण मस्त. इथे. हो. जय श्रीकृष्ण. जय श्रीकृष्ण. ताई.